य नमः दामोदराय नमः सङ्कर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः गुरुप्रजाभ्यो भयन्नः पशुभ्यः तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मी नारायणाभ्याम् उत्तरायणे ग्रीष्मरितौ महामाङ्गल्य प्रथमासोत्तमे पुण्यपवित्रे शुभे विघ्नता परिसमाप्त्यर्थम् महागणपति स्मरणञ्च

जे कुत्रुखं तो अस्तुत्री ममो बिलने चवचिने नमो बर्मि चरूथिने चम श्रुताय च्रुत सेना देवता वरुणो दे कर्पूर गौरम करुण संसार सारम भुजगेन्द्रहार वसन्तम् हृदयारविन्दे भवम् भवानीसहितम् नमामिरस्तु उत्तरोत्तरवृद्धिरस्तु श्रीविश्वेश्वरः प्रसन्नोऽस्तु सत्या सन्तु यजमानस्य कामाः नमः पार्वतीपदये हारा, हारा महा

वासुदेवाय नमः प्रद्युम्नाय नमः गुरुप्रजाभ्यो भजन्नः पशुभ्यः तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मी नारायणाभ्याम् उत्तरायणे ग्रीस्मरितौ महामाङ्गल्य प्रथमासोत्तमे पुण्यपवित्रे शुभे विघ्नता परिसमाप्त्यर्थम् महागणपति स्मरणञ्च करिष्तते नमः जाते रुद्र शिवातनूरघोरापापकासिनी संतमया गिरी संता विजा कसी जा मिखुंगिरी संत हस्ते विभर्ग तवे शिवांगिर द्रता कुरु मिटवा विजयं धनु कपर्दिनो विशल्यो बाणवान्नुदार जाो मृढ़वांगंधर्वा आखान स्वामींद्र स्वाम अम्मा जदेवे कुत्रियायुगन तो अस्तुत्रियाज मा नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरूथिने च नमः श्रुताय च श्रुतसेनाय देवता वरुणो दे कर्पूरगौरम् करुणावतारं संसारसारं भुजगेन्द्रहारम् वसन्तं हृदयारविन्दे भवानी भवानीसहितम् नमामि धिरस्तु उत्तरोत्तर वृद्धिरस्तु श्रीविश्वेश्वरः प्रसन्नोऽस्तु सत्या सन्तु यजमानस्य कामाः नमः पार्वतीपदये हारा हार महादे